श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। कर्मयोगः। कर्मयोगः। Now chapter 3rd, in that 23rd verse. Just repeat after me 3 times. यदि ह्यहम् यदि ह्यहं यदि यदि ह्यहं न वर्तेय यदि ह्यहं न वर्तेय यदि ह्यहं न वर्तेय यदि ह्यहं न वर्तेय 3 times. यदि ह्यहं न वर्तेय यदि ह्यहं न वर्तेय यदि ह्यहं न वर्तेय जातु कर्मण्य जातु कर्मण्य जातु जातु कर् जातु कर्मण्य तन्द्रितः जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः जातु कर्मण्य तन्द्रितः जातु कर्मण्यतन्द्रितः यदि ह्यहं न वर्तेय जातु कर्मण्य तन्द्रितः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः वेरी गुड। यदि ह्यहं न वर्तेय जातु कर्मण्य तन्द्रितः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानु मम वर्त्मानु मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते 3 times. मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ मनुष्याः पार्थ मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः
मनुष्याः पार्थ सर्वशः मनुष्याः मनु पार्थ सर्वशः मनुष्याः पार्थ सर्वशः मनुष्याः मनु half half, okay, here मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः 3 times मनुष्याः पार्थ सर्वशः मनुष्याः सर्वशः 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 मनुष्याः पार्थ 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 सर्वशः okay मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः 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 यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि ह्यहं न वर्तन्ते जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि ह्यहं न वर्तन्ते यदि जातु ह्यहं कर्म न वर्तेय यदि ओ ह्यहं न वर्तेय जातु यदि कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः 3 times यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि ह्यहं Manushya, न everything is sha sha sha. Okay. Manushya Partha Sarvashah. Sa is this light. Last one is Shah. Manushya Partha Sarvashah. मनुष्याः पार्थ सर्वशः Very good. यदि ह्यहं मनुष्य न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः यदि अहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः One यदि more time. अहं
यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ कर्मसु सर्वशः यदि ह्यहं न वर्तेय जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः very good. Okay. Hari Om हरि Tat ओम Hari Om Tat Sat. हरि ओम तत्सत्